ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्रे पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य प्रथमस्य पादस्य चतुर्थः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं गृधिपण्योर्दकौचा इति। अस्य सूत्रस्य अर्थः दृष्टः यत् गृध अपि च पण इति आभ्यां धातुभ्यां स इति प्रत्ययः भवति, किदुद्भावः तस्य भवति। अपि च उभयोः धातोः क्रमशः दकारान्तादेशः ककारान्तादेशश्चापि भवति इति। गृत्सः कामदेवः पक्षः इति उदाहरणद्वयं तत्र साधितं, गृत्सः पक्षः इति। ततः अशेः सरः इति पठितम्। अशधातोः सरप्रत्ययः भवति, अक्षरमिति उदाहरणं साधितम्। ततः वसेश्च इति सूत्रं पठितं। वसधातोः सरप्रत्ययः भवति, वत्सरः इति उदाहरणं साधितं। ततः पूर्वाच्चित् इति सूत्रं पठितं। तत्र सपूर्वाच्चित् इति सूत्रं पठितं। सम्पूर्वाच्चित् इत्यपि क्वचित् पाठः दृश्यते। तत्र उपपदत्वे सति, नाम पूर्वपदत्वेन उपपदभूतः कश्चन शब्दः यदि भवति तस्मात् परतः वसधातोः सरप्रत्ययः भवति, संवत्सरः इति उदाहरणं साधितं। ततः कृधूमदिभ्यः कित् इति सूत्रं पठितम्। अस्य कृ इत्यादिभ्यः धातुभ्यः सर इति प्रत्ययः भवति, तस्य च किदुद्भावः भवति। अतः तत्र बाहुलुकातषत्वे सति बाहुलुकान्नषत्वम् इति यद् मूले उक्तं तत्र धूसरः मत्सरः इत्यादीनि उदाहरणानि सिद्धानि भवन्ति। प्रकृते मूले विद्यमाना एषा पङ्क्तिः मया गतपाठे न पठिता वा इति। सत्यं कृसरः धूसरः मत्सरः, न सा चर्चा तु अन्यत्र आसीत् प्रायः। अस्तु, प्रकृते बाहुलुकात् षत्वं न भवति। अस्तु, तर्हि कृसरः धूसरः मत्सरः मत्सरा इत्यादीनि उदाहरणानि साधितानि। ततः पतेरश्चलः इति सूत्रं पठितं। तत्र पतधातोः सरप्रत्ययः भवति, धातोः तकारस्य च लत्वं भवति। पत्सलः पन्थाः इति उदाहरणं साधितं। ततः तृण्युऋषिभ्यां सरन् इति अग्रिमं सूत्रं पठितं। तत्र तन्युऋषिभ्याम् इति तन अपि च ऋष आभ्यां धातुभ्यां सरन् इति प्रत्ययः भवति। तसरः ऋक्षरः इति उदाहरणद्वयं साधितं। ततः पीयुक्वणिभ्यां कालन् ह्रस्वः सम्प्रसारणं च इति सूत्रं पठितं। तत्र पीयुः इति सौत्रः धातुः भवति, अपि च क्वणधातुः भवति। आभ्यां कालन् इति प्रत्ययः भवति, क्रमशः धातोः ह्रस्वः सम्प्रसारणं चापि भवति। अतः पियालः कुणालः इति उदाहरणद्वयम् अत्र साधितं। पियालः नाम वृक्षभेदः भवति, कुणालः तु देशविशेषः भवति। ततः कटिकुषीभ्यां काकुः इति सूत्रं पठितं। कट अपि च कुश आभ्यां धातुभ्यां काकुप्रत्ययः भवति। कटाकुः कुशाकुः इति उदाहरणद्वयमत्र साधितं। ततः सर्तेर्दुक्च इति सूत्रं पठितं। सृधातोः काकुप्रत्ययः भवति, धातोः च दुगागमः भवति। तत्र सृदाकुः इति उदाहरणं साधितं। ततः वृतेर्वृद्धिश्च इति अस्माभिः साधितम्। अतः तत्र वार्ताकुः इति नाम तत्र सूत्रस्य उदाहरणं दृष्टं। यद् वृतधातोः
काकु इति प्रत्ययः भवति, धातोः वृद्धिश्च भवति, अतः तत्र वार्ताकुः इति उदाहरणम् अस्माभिः साधितं। बाहुल्कात् उकारस्य अत्वं वार्ताकम् इत्यपि पक्षे भवति इति तत्र उक्तम्। ततः पर्देर्निति सम्प्रसारणमल्लोपश्च इति अग्रिमं सूत्रं पठितं। तत्र पर्दकुत्सिते शब्दे इति धातोः काकु इति प्रत्ययः भवति, तस्य नित्वं भवति, धातोः सम्प्रसारणम् अकारस्य च लोपः भवति, प्रदाकुः इति उदाहरणं वृश्चिकादिषु अर्थेषु साधितं। ततः श्रूयुवचिभ्यो न्युजागूजक्नुचः इति सूत्रं पठितं। सु यु वच एभ्यः धातुभ्यः क्रमशः अन्युच आगूच आगूच अक्नुच एते प्रत्ययाः भवन्ति इति सूत्रस्य अर्थः दृष्टः। ततः तत्र यवागूः इति उदाहरणं, तत्र आदौ तु सरण्युः इति प्रथमम् उदाहरणं, द्वितीयं यवागुः, तृतीयं वचक्नुः इति उदाहरणं च तत्र साधितं। ततः आनकः शीङ्भियः, आनकः शीङ्भियः इति सूत्रं पठितं। तत्र शीङ् धातुः अपि च भी धातुः भवति, आभ्यां धातुभ्याम् आनक इति प्रत्ययः भवति। शयानकः, अजगरः, भयानकः इति च रूपान्तरमत्र भी धातुः साधितं। ततः आणको लूधू शिखिधायिभ्यः इति सूत्रं पठितं। लूधू शिखि धाय एभ्यः धातुभ्यः आणक् इति प्रत्ययः भवति। लवाणकं, धवाणकः, सिंहाणकः इमानि रूपाणि साधितानि। प्रचोदरादित्वात् पक्षे कलोवः भवति, सिंहाणं नासिकामले, धाणकः इत्यादीनि उदाहरणानि तत्र साधितानि। ततः उल्मुखदर्विहोमिनः इति सूत्रं पठितं। तत्र उल्मुखदर्विहोमिन् एते शब्दाः सूत्रेण अत्र निपातिताः। तत्र उषदाहे तत्र शस्यलः मुखप्रत्ययश्च निपातितः, उल्मुखम् इति रूपं साधितं। तृणातेर् अर्विः इति प्रत्यये सति दर्विः इति सूत्रम् इति उदाहरणं साधितं। जुहोतेर्मिनिः अत्र निपातितः, होमिन् इति शब्दस्य होमी इति रूपं च साधितं। ततः ह्रियः कुग्रश्च लोवा इति सूत्रं पठितं। ह्रीधातोः कुगागमः भवति, धातोः रेफस्य लकारादेशः विकल्पेन भवति। ह्रीकुः ह्लीकुः इति उदाहरणद्वयं साधितं लज्जावान् इत्यर्थे। ततः हसिमृगृण्वामिदमिलूपूधुर्विभ्यस्तन् इति अग्रिमं सूत्रम् अस्माभिः पठितम्। एतेन सूत्रेण हसमृगृ इत्यादिभ्यः धातुभ्यः तन् प्रत्ययः भवति इत्युक्तं। तीतूत्र इत्यादिना इट् न भवति, अतः हस्तः, मर्तः, गतः, एतः, कर्बुरः, वातः, अन्तः, दन्तः, लोतः, पोतः, धूर्तः, बाहुलकात् तुसेर्दीर्घश्च, तूस्तं पापं, धृर्जटा च इति इमानि उदाहरणानि च अत्र अस्माभिः साधितानि। तदनन्तरं नञ्ञाप इट् च इति सूत्रं पठितं। नै उपपदे सति आपधातोः तन् इति प्रत्ययः भवति, तस्य इडागमश्च भवति, नापितः इति उदाहरणं साधितं। ततः परं तनिमृङ्भ्यां किच्च इति सूत्रं पठितं। तन् अपि च मृङ्गाभ्यां धातुभ्यां तत्र तन् आभ्यां धातुभ्यां तन् इति प्रत्ययः भवति, तस्य किदुद्भावः च भवति, ततं मृतम् इति उदाहरणं द्वयं साधितं। ततः अञ्जिघृसिभ्यः क्तः इति सूत्रं पठितम्। अञ्ज इत्यादिभ्यः धातुभ्यः नाम अञ्ज घृ सृ एभ्यः धातुभ्यः क्तप्रत्ययः भवति। अक्तं घृतं सितम् इत्यादीनि उदाहरणानि क्रमशः अत्र अस्माभिः साधितानि। एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। नञ्ञाप इट् इति नै उपपदे आप्लव्याप्तौ इत्यस्मात् तन् प्रत्ययः इडागमश्चेत्यर्थः। नापित इति बाहुलकान्नयो नलोपाभावः। क्षुरीमुण्डी दिवा कीर्ति नापितान्तावसायिनः इत्यमरः। तनिमृङ्भ्यां किच्च तनुविस्तारे मृङ् प्राणत्यागे
आभ्यां तं स्यात् स च किदित्यर्थः ततमिति कित्वादनुनासिकलोपः ततं वीणादिकं वाद्यमित्यमरः अजीघृसिभ्यक्तः अञ्जिघृसिभ्यक्तः अञ्जो व्यक्तिं रक्षणकान्तिकदिषु घृक्षरणदीप्तयोः दीप्त्योः क्षीयबन्धनेभ्यः क्तः स्यात् अक्त इति न लोपे कुत्वे च रूपम् इति एतावत् पर्यन्तं व्याख्याभागं वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे उणादिप्रकरणस्यास्य तृतीयस्य पादस्य चतुर्थः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्यास्य तृतीयस्य पादस्य पञ्चमः पाठः तत्र आरब्धः भवति। पञ्चमस्य अस्य पाठस्य आरम्भे अग्रिमं सूत्रम् अस्माभिः यत् पठनीयं वर्तते तद्धि भवति दुतनिभ्यां दीर्घश्च इत्यस्ति। प्रकृते दुतनिभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति, अपि च दीर्घ इति प्रथमान्तं भवति, च इति तु अव्ययपदं भवति। तत्र प्रकृते अञ्जि सृघि नैव कथं सूत्रम् अञ्जि घृसिभ्यः क्तः इत्यतः क्तः इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति दुगतौ तनुविस्तारे आभ्यां क्तः स्यात् धातोर्दीर्घश्च इति। तर्हि दु एतस्मात् क्तप्रत्ययः एतेनैव दीर्घोऽपि भवति, दूतः इति सिद्ध्यति, रूपं सिद्ध्यति। तदनन्तरं नाम तदेव यः सन्देशवाहकः भवति, सन्देशं नयति सः, तनधातोः क्तप्रत्यये तदेव तत्र धातोः दीर्घः अपि भवति। व्याख्याता कथयति तस्य कित्वान् न लोपे दीर्घे रूपम् इति। एवं खलु, नाम प्रकृते कित्वान् न लोपे, नाम कितुपरकत्वे सति न लोपः भवति। अनुदात्तोपदेशो नित्यनोत्यादिनामनासिलोपो झलिङ् इति इत्यनेन। अतः ता त पुनः एतेन सूत्रेणैव दीर्घः तातः विभक्तिकार्ये कृते तातः इति रूपं सिद्धं भवति। तातः इत्येतस्य नाम पितुः कृते अपि उच्यते तातः इति। कश्चन प्रियः यः भवति तस्य कृतेपि तात इत्युच्यते। कश्चन लघुः भवति यदि तस्य कृतेपि तातः इत्युच्यते। सम्यक्, अस्तु। ततः अग्रिमं सूत्रं पश्यामः। जेर्मुच्चोदात्तः इत्यस्ति। तत्र जेः इति पञ्चम्यन्तं भवति, मुट् इति प्रथमान्तं भवति। मुट् इति नास्ति, मूट् इति अस्ति। मूट् इति प्रथमान्तं भवति, च इति अव्ययं भवति, उदात्तः इति प्रथमान्तं भवति। अञ्जि घृसिभ्यः इत्यादि सूत्रात् क्तः इत्यनुवर्तते। सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति जिजये अस्मात् क्तप्रत्ययः स्यात् तस्य चोदात्तः न क्तप्रत्ययः उदात्तः भवति। मूढागमः धातोर्दीर्घश्च स्यात्। वस्तुतः स च उदात्तः इति वक्तव्यं। मूढागमः धातोर्दीर्घश्च स्यात् इति। सम्यक्। तर्हि जि ता मूढागमः, मूटः टकारः एव इति संज्ञकः, मू तथैव तिष्ठति। जि मूत धातोर्दीर्घः, जी मूत इति रूपं। सम्यक्। कोऽर्थः? मेघस्य नामान्तरमपि भवति खलु जीमूत इति। सत्यं, मेघस्य कृते एव उच्यते। ततः अग्रे
लोष्टपलितौ इति अस्ति सूत्रं मूले व्याख्यायां च। एतौ निपात्येते इति कथयति व्याख्याता। निपातनप्रकारमेवाह लुनातेरिति मूले पश्यन्तु। लुनातेः क्तः तस्य सुट् खलु लूयछेदने धातुः भवति खलु। लक्ष्यमस्ति लोष्टं, सम्यक्। तर्हि लू त तस्य सुडागमः, लू स्त धातोर्गुणः, लो स्त षत्वं लोष्ट, तदेव व्याख्याता कथयति लूयछेदने अस्मात् क्तप्रत्ययः सुडागमः धातोर्गुणश्च निपात्यते इत्यर्थः। षत्वम् अस्माभिः कर्तव्यं केन? आदेशप्रत्यययोः इत्यनेन। यदागमन्यायेन सुट् प्रत्ययावयवः भवति, प्रत्ययावयवसकारभूतस्य षत्वम् आदेशप्रत्यययोः इत्यनेन भवति इति अत्र अवगन्तव्यं। ततः लोष्टानि लोष्टवः पुंसि इत्यमरः। अस्तु, नाम नपुंसकलिङ्गे अपि भवति, स्त्रीलिङ्गे पुल्लिङ्गे अपि भवति इति भावः। एवं खलु। ततः पलितं जरसा शौक्ल्यम् इति च। पलितौ पलितशब्दोऽपि अस्ति खलु। तत्र पलधातोः क्तप्रत्यये इडादिकं निपातितम् इति अवगन्तव्यम्। वा न वा? इडनिषेधः प्राप्तः भवति अत्र तीतूतर्थः स इत्यादि सूत्रात्, परन्तु सः निपातितः, पलित इति शब्दः साधितः, अर्थः व्याख्यात्र उक्तः एव। ततः अग्रिमं सूत्रं पश्यामः। हृष्याभ्यामितन् इत्यस्ति। हृष्याभ्याम् इति पञ्चम्यन्तं भवति, इतन् इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति ह्रियहरणे श्यैं गतौ आभ्याम् इतन् प्रत्ययः इत्यर्थः इत्युच्यते। सम्यक्। अतः उदाहरणं पश्यामः। तत्र हरितश्यैतौ वर्णभेदौ इति। हृ अपि च श्य, हृ धातुः इतन्, धातोः गुणः भवति, हर इत, इतनः इत अवशिष्यते। हरित श्येतौ, श्यै इति वर्तते खलु धातुः। तस्य आदेशोपदेशः इत्यनेन आत्वं श्या इतन् प्रत्ययः, श्या इत गुणः, श्येत वर्णभेदौ, नाम वर्णस्य नामान्तराणि इमानि भवन्ति, नामान्तरे इमे भवतः इति भावः। श्येत् इति कृष्णवर्णस्य नाम भवति। हरितस्तु प्रसिद्धः। तदेव व्याख्याता कथयति इतनि आदगुणः क्व श्येत् इत्यत्र कथयति, परन्तु आत्वमपि ततः पूर्वं न विस्मर्तव्यम्। अस्तु, तदनन्तरम् अग्रिमं सूत्रं पठामः। न ततः पूर्वं व्याख्याता किमपि कथयति वर्णभेदाविधि कोशं कथयति पालाशो हरितो हरित् शुक्लशुभ्रशुचिश्वेत इति चामरः। अस्तु, अग्रे मूले व्याख्यायां च सूत्रं भवति रुहेरश्चलो वा। रुहेः इति पञ्चम्यन्तं भवति, रः इति षष्ठ्यन्तं च इति अव्ययं, लः इति विधीयमानं प्रथमान्तं, वा इति अव्ययपदं च भवति। सम्यक्। प्रकृते हृष्याभ्याम् इतन् इत्यस्मात् इतन् इत्यनुवर्तते। सूत्रार्थः व्याख्यात्र उच्यमानः वर्तते। रुहबीजजन्मनि अस्मात् इतन् स्यात् धातुसम्बन्धिरेपस्य लकारः वा इत्यर्थः। सम्यक्। कथयति रोहितो मृगमत्स्ययोः, मृगार्थे रोहित न रुह इतन्, रुह इत धातोः गुणः, रोह इत रोहित इति सिद्ध्यति। रोहितः
मृगमत्स्ययोः लत्वं पाक्षिकं नाम विकल्पेन लत्वमपि भवति खलु, अतः तत्र कथयति किं लोहितं रक्तं नाम रक्तवर्णविशेषस्य नामान्तरं लोहितमिति भवति। व्याख्याता कथयति रोहित इति रोहितश्चामरो मृगाः रोहितो मद्गुरः शालः लोहितो रक्तः इति चामरः इति अत्र कोशोदाहरणमपि दत्तम्। अग्रे सूत्रं दृश्यते मूले व्याख्यायां च पिषेः किच्च इति पिषेः इति पञ्चम्यन्तं कितिति प्रथमान्तं च इति अव्ययपदं भवति। हृष्याभ्यामितन्नित्यतः इतन्नित्यनुवर्तते। सूत्रार्थः उच्यते व्याख्यात्र पिष अवयवे अस्मात् इतन् स्यात् स च किदित्यर्थः। सम्यक्। अतः पिष इत पिशित कित्वात् न लघुपदगुणः इति कथयति व्याख्यातः। कित्वफलमिदमेव, अन्यथा अपेक्षितं पिशितम् अनिष्टं पेषितम् इति भवति स्म। तन्मा भूते तदर्थं कित्वारोपः इतनीकृतः अत्र। सम्यक्। पिशितं मांसम् इत्युक्तम्। अग्रे सूत्रं दृश्यते मूले व्याख्यायां च श्रुदक्षिस्पृहि गृहिभ्य आयः इति। तत्र श्रुदक्षि स्पृहि गृहिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति पदम्। आय्यः इति प्रथमान्तं भवति पदम्। व्याख्याता सूत्रार्थं कथयति श्रुश्रवणे दक्षवृद्धौ स्पृहहिंसायां गृहुग्रहणे चत्वारः वर्तन्ते खलु एते एभ्यः आय्यप्रत्ययः स्यात् इति। सम्यक् इति बहवः। अस्तु, तर्हि क्रमशः रूपाणि पठामः। श्रु इति प्रथमः धातुः वर्तते, ततः आय्य इति प्रत्ययः कृतश्चेत् श्रवाय्यः इति सिद्ध्यति। तर्हि श्रु आय्य धातोरुगुणः अवादेशः श्रव आय्य श्रवाय्य। श्रवाय्यो यज्ञपशुः इति यज्ञनिमित्तीकृत्य यः पशुः प्रयुज्यते स्पर्शादिकं कर्तुं गोदो तस्य दोहनादि नाम क्षीरादि सम्प्राप्य यज्ञाय घृतादिकं सर्वं क्रियते खलु, तदर्थं विशिष्टाः पशवः भवन्ति स्म। ते यज्ञपशवः इत्युच्यन्ते स्म। ते श्रवाय्याः भवन्ति स्म इति भावः। अस्तु, श्रवाय्यपदवाच्याः भवन्ति स्म इति। अग्रे दक्षधातुः वर्तते। ततः पूर्वं व्याख्याता किमपि कथयन्नस्ति, तदपि पश्यामः वा। सूत्रार्थम् उक्तवान्। अग्रे कथयति अत्र स्पृहि गृहि इति ण्यन्तौ। एवं खलु, नाम स्पृहधातुः गृहधातुः च ण्यन्तौ ताभ्याम् आय्यप्रत्यय अयामन्ताल्वा येन विष्णुषु इति अस्ति खलु इति णेरयादेशः इति भावेन उदाहरति। अस्तु, तयोः चर्चा यदा भविष्यति तदा पश्यामः। अग्रे धातुः वर्तते दक्षि। दक्षवृद्धौ वृद्ध्यर्थकः खलु। किम् उदाहरणं? दक्षाय्यः। तर्हि दक्षधातोः आय्यप्रत्ययः दक्षाय्य कोऽर्थः? गरुडो गृध्रश्च। इदानीं स्पृहि धातोः विषये यः विशेषः उक्तः, किमुक्तम्? अत्र स्पृहि गृहि नाम एतद् धातुद्वयम् ण्यन्तं वर्तते, नाम इति ण्यन्तौ इत्युक्तं खलु। तदेव। अपि च तेषाम् आय्यप्रत्यये अयामन्ताल् यत्र विष्णुति णेः अयादेशः भवति इति पूर्वं पठितः खलु। इति भावेन उदाहरति स्पृहयाय्य मूले उदाहृतं खलु स्पृहयाय्यः इति। तर्हि स्पृहधातुः तस्मात् आय्यप्रत्ययः ण्यन्तः अयं स्पृहि आय्य। अत्र णेः लोपः न भवति, परन्तु णेः अयादेशः भवति। स्पृहय आय्य स्पृहयाय्य नक्षत्रविशेषस्य संज्ञा भवति इति भावः। सम्यक्। स्पृहयाय्य इति दिधिषाय्यः मूले। पूर्वं मूले किमुक्तं? स्पृहयाय्यः। तदनन्तरं गृहयाय्यो गृहस्वामी इत्यपि वर्तते।
व्याख्यायां स्पृहयाय्येदनन्तरम् इति अस्ति खलु, तदनन्तरं पूर्णविरामः स्थापनीयः। भवतां पुस्तके यदि अस्ति तर्हि क्लेशो नास्ति। अस्तु, तर्हि अग्रे कथयति। दिधिशाय्यः, नैव क्षन्तव्यः, एकम् उदाहरणं साधितमेव। गृहयाय्यः, तर्हि गृहयाय्यः इति गृहस्य स्वामी यः भवति तस्य कृते उच्यमानम् इदं पदं भवति, विशिष्टं पदम्। अस्तु, अग्रिमं सूत्रं पश्यामः। दिधिशाय्यः इत्यस्ति। सूत्रे एकमेव पदं भवति, प्रथमाविभक्तेः बहुवचनान्तं भवति, आय्यप्रत्ययान्तः इदं निपात्यते। कथयति इत्थं निपात्यते इत्यर्थः। निपातनप्रकारमेव आह। दधातेरिति मूले पश्यन्तु, दधातेर्द्वित्वम् इत्थं शुक्च। कथयति व्याख्याता लुधानि धारणपोषणयोः इत्यस्मात् आय्यप्रत्ययः दः आय्य द्वित्वम् आकारस्य इत्वं, द्वित्वं जातं खलु, दः दः आय्य आकारस्य इत्वं नाम उभयत्र धी धी आय्य अभ्यासकार्यं च भवति, अभ्यासचरचित्यादिकं दी धी आय्य शुक् च निपात्यते। दीधीष आय्य दीधीषाय्य इत्यर्थः। दीधिषाय्य इति प्रयोगस्थलमाः मित्र इवेति मूले पश्यन्तु। मित्र इवयो दिधिषाय्यः। विशिष्टः अयमपि प्रयोगः। मानवः नाम यः मित्र इव भवति सः दिधिषाय्य भवति इत्युच्यते। तर्हि मित्रम् इव इति नोक्तं, मित्र इव इत्युक्तं। मित्रः इति पुल्लिङ्गे इति उक्तं चेत् तर्हि तु सूर्यः इति अर्थः भवति। अस्तु, अग्रिमं सूत्रं पश्यामः। अष्टाध्याय्यामपि अस्माभिः विर्काट्येण्यण एण्यण् इति प्रत्ययः पठितः, परन्तु अत्र एण्य इति अस्ति। अस्तु, सूत्रं वर्तते वृञ एण्यः इति। वृञः इति पञ्चम्यन्तम्, एण्यः इति प्रथमान्तं। व्याख्यातसूत्रार्थं कथयति वृञं वर्णे अस्मात् एण्यप्रत्ययः इति। सम्यक्। वृ एण्य धातोः गुणः वर एण्य वरेण्य इति सिद्ध्यति। गुणे वरेण्य इति रूपं, गुणः भवति धातोः इति भावः। अग्रे कथयति व्याख्याता मुख्य वर्यवरेण्याश्च इत्यमरकोशः। मुख्यः यः भवति, वर्यः यः भवति, सः वरेण्यः भवति इति भावः। सम्यक्। वर्णाय योग्यः वा यः भवति सः वरेण्यः। अग्रिमं सूत्रम् अस्ति मूले व्याख्यायाञ्च। स्तुवः क्सेयश्छन्दसि। स्तुवः इति पञ्चम्यन्तं भवति, क्सेय्यः इति प्रथमान्तं भवति, छन्दसि इति तत्र सप्तम्यन्तं च भवति। कथयति ष्टुञस्तुतौ, व्याख्यातसूत्रार्थं कथयति ष्टुञस्तुतौ अस्मात् छन्दसि क्सेय्य प्रत्यय इत्यर्थः। स्तुषेय्यं पूर्वर्चसं। तर्हि स्तु क्सेय्य, तस्य सेय्य इति अवशिष्यते, ककारस्य इति संज्ञा भवति। तदेव कथयति, तस्य फलं कथयति व्याख्यातः कित्वान्न गुणः, अन्यथा स्तोषेय्य इति किमपि अनिष्टं भवति स्म। कथयति कित्वान्न गुणः प्रत्ययावयवत्वात् षत्वं। सम्यक्। अतः स्तुषेय्यं पूर्वर्चसं। पुरुषस्य नाम पुरोः वर्चः यद् वर्तते तस्य तत् स्तुषेय्यं वर्तते इति भावः। विशिष्टार्थः तु वेदे एव द्रष्टव्यः। राजेरन्यः इति अग्रिमं सूत्रं भवति। राजेः इति पञ्चम्यन्तं पदं भवति, अन्यः इति प्रथमान्तं भवति। व्याख्यातसूत्रार्थं कथयति राजरुदीप्तौ अस्मात् अन्यप्रत्ययः। सम्यक्।
अन्येति प्रत्ययो भवति। ततः अग्रे कथयति। नाम उदाहरणं पश्यति। राजन्यः वह्निः। तर्हि राजधातोः अन्यप्रत्ययः राजन्य तावदेव विभक्तिकारे राजन्यः कोऽर्थः वह्निः। व्याख्याता कथयति मूर्धाभिषिक्तो राजन्यः इति क्षत्रियवाचि तु राजश्वशुरादिति यत् प्रत्यये बोध्यः स च तद्धिते साधितः अस्माभिः। सः प्रयोगः भवतु। अग्रे गच्छामि। वह्न्यर्थे राजन्यः अत्र औणादिकसूत्रेण साधितः। अग्रे सूत्रं भवति श्रुरम्योश्च। सम्यक्। तत्र श्रुरम्योः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। पञ्चम्यर्थे षष्ठी यत्र भवति च इति अव्ययपदं भवति। राजेरन्यः इत्यतः अन्यः इति अनुवर्तते। श्रु अपि च रमि अनयोः इतरेतरयोगद्वन्द्वः भवति। तद् व्याख्याता कथयति सूत्रार्थं श्रु हिंसायां रमुक्रीडायाम् आभ्याम् अन्यप्रत्ययः स्यात्। अतः तत्र श्रु अन्य गुणः शर अन्य शरण्य विभक्ति कार्यकृते शरण्यं रसाभ्याम् इति णत्वम् इति कथयति व्याख्याता। रमधातोः अन्य रम अन्य रमण्य णत्वं रमण्य रमण्यम् इति उदाहरणं भवति। तत्र शरण्यं नाम आश्रयस्थानविशेषः, रमण्यं नाम गृहादिकम्। अस्तु, अग्रे सूत्रं भवति अर्तेर्निच्च। अर्तेः पञ्चम्यन्तं नित् इति प्रथमान्तं च इति अव्ययपदं भवति। तत्र प्रकृते तदेव राजेरन्यः इत्यतः अन्येति प्रत्ययः अनुवर्तते। व्याख्यातसूत्रार्थं कथयति ऋगतौ अस्मात् अन्यप्रत्ययः स च नित्यर्थः नित्यं स्वरार्थम् अरण्यं। तर्हि ऋ अन्यधातोः गुणः तदेव कथयति अग्रे व्याख्याता। अन्यप्रत्यये गुण इति भावः अरण्यम् इति भवति। कोशम् अपि प्रस्तौति व्याख्याता अटव्यरण्यं विपिनं मिथ्यमरः। सम्यक्। अग्रे सूत्रं वर्तते पर्जन्यः इत्यस्ति। प्रथमान्तं पदम् एकमेव पदं भवति। अत्र इत्थं निपात्यते इत्यर्थः। नाम निपातनमत्र पर्जन्यशब्दस्य विधीयते। किं निपात्यते तद् कथयति व्याख्याता निपातनमेवाह पृषुसेचन इति मूले उक्तं खलु। पृषुसेचने अस्मात् अन्यप्रत्ययः षकारस्य जकारः लघूपदगुणः इति भावः। सम्यक्। पर्जन्यः इति सिद्ध्यति। जकारेण व्यवधानान् णत्वम् अन्यथा पर्जन्यः इति भवति स्म। यतः णकारः अट्कुप्वादिषु न पठितः इति भावः। सम्यक्। पर्जन्यः शक्रमेघयोः शक्रार्थे मेघार्थे च प्रयुज्यते इति भावः। सम्यक्। अग्रे सूत्रं दृश्यते मूले व्याख्यायां च वदेरान्यः इति। वदेः पञ्चम्यन्तम् आन्यः इति प्रथमान्तं। तत्र व्याख्यातसूत्रार्थं कथयति वदव्यक्तायां वाचि अस्मादान्यप्रत्ययः स्यात्। पूर्वम् अन्य आसीत् प्रत्ययः, अधुना आन्यः इति अस्ति। तर्हि वदान्य इति मूले कथयति वदान्यः त्यागी वाग्मिनोः। व्याख्याता अपि कथयति स्युर्वदान्यस्थूललक्ष्यदानशौण्डाः बहुप्रदे इत्यमरः एते अन्येपि अर्थाः अत्र भवन्ति इति भावः। तर्हि वाग्मीयः भवति अथवा तदेव त्यागी इत्यपि अर्थः मूले उक्तः वर्तते। अन्ये अर्थाः अमरकोशमादाय व्याख्यात्रापि उक्ताः वर्तन्ते। भवतु। अग्रे सूत्रं भवति मूले व्याख्यायाञ्च। तत्र अमिनक्षि यजिवधिपतिभ्यो त्रन् पदच्छेदः द्रष्टव्यः। अमिनक्षि यजिवधिपतिभ्यः इति पञ्चमी बहुवचनान्तं भवति। अत्रन् इति प्रथमान्तं भवति। अम्यादीनाम् इतरेतरयोगद्वन्द्वः भवति। तांश्च अर्थनिर्देशपूर्वकं पठन्नस्ति व्याख्याता। पश्यामः किं कथयति। अमगत्यादिषु
नक्षगतौ यजदेवपूजादौ वधहिंसायां पतलगतौ कति सन्ति? पञ्च सन्ति प्रायः। एभ्यः अत्रन् प्रत्यय इत्यर्थः। इति कथयति। यद्यपि तत्पुरुषप्रकरणे नभ्राण्णपादिति सूत्रे नक्षत्रमिति साधितं तथापि तद्व्युत्पत्त्यन्तरमिति बोध्यम्। एतद् उणादिसूत्रगता व्युत्पत्तिः। एवम् अन्येपि शब्दाः केचन तथा पठिताः खलु अस्माभिः। ये उणादिनापि सिद्ध्यन्ति, अष्टाध्याय्यामपि अष्टाध्यायीसूत्रेणापि सिद्ध्यमानाः सन्ति। यथा स्वप्न इति शब्दः आगतः आसीत्, तत् स्मरामि। अस्तु, भवतु। तर्हि अमधातोः अत्रन् प्रत्ययपरतः अमत्रं कोऽर्थः? भाजनमिति मूले प्रदत्तमर्थः। द्वितीयः धातुः परिगणितः नक्षगत्यर्थकः, एवं खलु? तस्मात् अत्रन् प्रत्यये नक्ष अत्र नक्षत्र नक्षत्रम् इति सिद्ध्यति। यजधातोः यजत्रः इति च भवति। कोऽर्थः? यजत्रः होता, अग्निहोत्रः, अग्निहोत्रादिकं यः करोति, अग्निहोत्रं यः करोति, यजते यः। अस्तु, यथा कर्तृर्थे खलु उणादयः, क्वचिदेव भिन्ने विशिष्टार्थे बाहुल्कात् उच्यन्ते, तावदेव। वधहिंसायां वधत्र इति क्वचित् वधत्र इत्यपि पाठः दृश्यते, द्रष्टव्यं। वस्तुतः वधत्र इत्येव उचितं। वधत्रम् आयुधम्, अत्र मम पुस्तके यदस्ति तत्र बकारः एव अस्ति, वस्तुतः वकारः भवेत्। वधत्रम् आयुधं, पतधातुः अस्ति अग्रिमः, तस्मात् अत्रनि पतत्रं तनूरूहम् इत्युच्यते। लोमविशेषः भवति खलु सः इति। इमानि उदाहरणानि अत्र भवन्ति। अग्रिमं सूत्रं पश्यामः। गडेरादेश्चकाः इत्यस्ति। गडेः इति पञ्चम्यन्तं भवति, आदेः इति षष्ठ्यन्तं भवति, च इति अव्ययपदं भवति, कः इति प्रथमान्तं भवति। अमिनक्षि इत्यादिसूत्रात् अत्रन्नित्यनुवर्तते। सूत्रार्थं कथयति व्याख्याता। गडसेचने अस्मादत्रं स्यात् आदेर्गकारस्य ककारश्चेत्यर्थः। सम्यक्। तर्हि गड अत्र आदिर्गकारस्य ककारः, कड् अत्र कडत्र कडत्रमिति गकारस्य गकारे रूपं। सम्यक्। ततः कोऽर्थः? कडत्रं कटिः इत्यर्थः भवति, भार्या इत्यर्थः दृश्यते। विशिष्टार्थः कोशोऽपि द्रष्टव्यः। भार्यार्थे तु कलत्रमिति साध्यते। अस्तु, व्याख्याता प्रस्तौति विचारं। ननु कथं कलत्रमिति प्रयुज्यते इत्याशङ्क्याः। डलयोरिति मूले पश्यन्तु। डलयोः एकत्वस्मरणात् कलत्रं, कलत्रं नाम डलयोः अभेदः उच्यते। अतः प्रकृतिडकारस्य लकारत्वेन पाठे कलत्रमित्यपि रूपं भवति इति भावः। एतत् प्रायः भागुरिमते वा इति चिन्तयामि, डलयोरेकत्वम् इति। तेनापि प्रयोगान् लक्ष्यीकृत्य एव इत्थम् उक्तं वर्तते। सम्यक्। अस्तु, अग्रे सूत्रं वर्तते। वृञश्चित् इत्यस्ति। वृञः इति पञ्चम्यन्तं भवति, चित् इति प्रथमान्तं भवति। अमिनक्षि इत्यादितः अत्रन् इत्यनुवर्तते। सूत्रार्थः भवति। व्याख्यात्रोच्यते। व्रीवर्णे अस्मात् अत्रन् चित् स्यात् इत्यर्थः। चित्तुं स्वरार्थं वरत्र। सम्यक्। तर्हि वृ अत्र, अत्रनः अत्र विशेषस्य धातोः गुणः। वर अत्र वरत्र, वरत्रा चर्ममयी रज्जुः इत्युच्यते। अत्रानि धातोर्गुणः कथयति अग्रे। नध्री वध्री वरत्रा च इत्यमरः। सम्यक्। अग्रे सूत्रं सुविदेः कत्रः। व्याख्यातु कत्रन् इति कथयन् अस्ति, कत्रः इति पाठः दृश्यते। कत्रन् इति पाठस्तु मूले नास्ति। व्याख्यातुः पुरतः जातु स्यात्, न ज्ञायते। अस्तु, तर्हि
सुविदेः इति पञ्चम्यन्तं भवति, कत्रः इति प्रथमान्तं भवति। सुपूर्वकात् विदधातोः कत्र इति प्रत्ययः भवति इति सूत्रस्य अर्थो भवति। कत्रस्य अत्र इति अवशिष्यते, ककारः कित् वर्तते, तदेव व्याख्याता कथयति सावुपदे विद ज्ञान इत्येतस्मात् कत्रन् इत्यर्थः, वस्तुतः कत्र इति वक्तव्यं। मूले कत्रन् इति न दृश्यते। सुविदत्रम् इति कित्वान् न गुण इति भावना। सुविद् अत्र, अत्र तु कित् वर्तते, अतः लघुपदगुणः न भवति। तर्हि किम् उदाहरणं, सुविदत्रं कुटुम्बकम् इति। कुटुम्बस्य नामान्तरं सुविदत्रम् इति भवति। विशिष्टाः शब्दाः अत्र पठितुं लभ्यमानाः सन्ति उणादिप्रकरणे। अग्रे सूत्रं भवति कृतेर्नुं च। सम्यक्। कृतेः इति पञ्चम्यन्तं, नुम् इति प्रथमान्तं भवति। सुविदेः कत्रः इत्यतः कत्रः इत्यनुवर्तते। अत्र व्याख्यात्र अत्रापि नित्करणमेव कृतं वर्तते, यथा गतसूत्रे कृतं वर्तते। तस्य सविधे तथा पाठः स्यात् जातः। सूत्रार्थं च कथयति कृतिछेदने अस्मात् कत्रं स्यात् धातोर्नुमागमश्च। तर्हि कृत अत्र धातोः नुम मित्वात् स्वरात् परतः आगत्य तिष्ठति। कृन्त् अत्र, कृन्तत्रं लाङ्गलं, नुमिरूपम् इति भावः। सम्यक्। तर्हि तद् लाङ्गलं हलः वा, तत् कृन्तत्रम् इत्युच्यते। कोशवाक्यं तु न उदाहर्तुम्, अर्थः मूले उक्तः एव भवतु। अथ च प्रत्ययविधायकं सूत्रमग्रे पठामः। व्याख्याता इङ्गितं करोति भृमृदृषि यजि। मूले सूत्रं पश्यामश्चेत् भृमृदृषि यजि पुनः पठामि। भृमृदृषि यजि पर्विपच्यमितमिनमिहर्येभ्यो तच। सम्यक्। प्रकृते भृमृदृषि यजि वर्पिपच्यमितमिनमिहर्येभ्यः इति पञ्चम्यन्तं भवति। अतच इति प्रथमान्तं भवति। भृमृदृ इत्यादि पदं प्रकृते नाम इत्यादि पदे इतरेतरयोगद्वन्द्वः भवति। व्याख्याता अर्थसहितान् एतान् कथयन्नस्ति। दश एते भवन्ति, अत एव मूले उक्तं दशभ्यः अतत् स्यात्। के एते अर्थसहितं पठामः। भ्रियभरणे मृङ्प्राणत्यागे दृशिर्प्रेक्षणे यजदेवपूजादौ पर्वपूरणे डुपचष्पाके अमगत्यादिषु तमुकाङ्क्षायां णमप्रह्वत्वे शब्दे च इत्ययोजने हर्यगतिकान्तौ एभ्यः अतच् प्रत्ययः इत्यर्थः। समीचीनम्। तत्र कथयति, उदाहरणानि पश्यामः। प्रथमः धातु भृ, अतचः अत अवशिष्यते, चित्करणं स्वरार्थं। धातोः गुणः भर अत भरतः इति जायते। भरतो मृत्युः, अग्रे मृधातुः अस्ति खलु अग्रिमः मृङ्प्राणत्यागे इत्येतस्मात् मृ मरतः मृत्युः। दृशधातुः दर्शतः सोमसूर्ययोः। सर्वत्र धातोः गुणः अत इति योजनीयं, तावदेव विभक्तिकार्ये कृते रूपाणि सिद्ध्यन्ति। यजधातुः अग्रिमः वर्तते। यजतः कः, ऋत्विक्। ततः पर्व इति धातुः पूर्णार्थकः खलु, अतः अतचि पर्वतः। डुपचष् पच अत पचतः। अत अमतः कः अर्थः, रोगः इत्युक्तं मूले। पचतः इत्यस्य को अर्थः, अग्निः। अमतः रोगः। अग्रे तमुकाङ्क्षायामिति खलु, तमतः तृष्णापरः इति कथयति मूले। तदनन्तरं तत्र णमप्रह्वत्वे णोनः इति भवति। नमतः प्रह्वः इति भावः। तत्र तदेव विनम्रः नमनशीलः यः वा भवति। ततः हर्येति अन्तिमः धातुः वर्तते खलु,
हर्यतः कोऽर्थः अश्वः इति अर्थः। इमानि उदाहरणानि अत्र भवन्ति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं भवति शिरञ्जिभ्यां कित् इत्यस्ति। शिरञ्जिभ्याम् इति पञ्चम्यन्तं भवति, कित् इति प्रथमान्तं भवति। भ्रूमृदृशि इत्यादि सूत्रात् अतच इत्यनुवर्तते। सूत्रार्थः भवति व्याख्याता कथयति पृषुसेचने रञ्जरागे आभ्याम् अतच कित् स्यात्। नाम आभ्याम् अतच इति प्रत्ययः भवति, स च किद् भवति इति भावः। सम्यक्। आं तर्हि पृष अत कित्वात् गुणः न भवति। पृषत् मृगो बिन्दुश्च इति मूले उक्तं। रञ्जधातोः रञ्ज अत इति अवस्थायां नकारलोपः एवं खलु। अन्यथा हलोपतः याज्ञिति एवं खलु। रजतम् इति रूपं तत्र सिद्धं भवति। ततः अग्रे कथयति व्याख्याता पृषन्ति बिन्दुपृषताः इत्यमरः। सम्यक्। अग्रिमं सूत्रं भवति खलतिः तावदेव। प्रथमाविभक्तेः एकवचनान्तमेव अत्र भवति। व्याख्याता कथयति इत्थं निपात्यते इत्यर्थः। नाम निपात्यते एतेन सूत्रेण। निपातनप्रकारमाः स्खलतेरिति स्खलसञ्चलने इत्यस्मादिति भावः। स्खलतेः सलोपश्च अतच प्रत्ययान्तस्य इत्त्वञ्च इति भावः। कथयति तदेव व्याख्याता सरलतया। अस्मात् अतच प्रत्यये अन्त्यस्य अकारस्य इत्त्वञ्च निपात्यते इत्यर्थः। सम्यक्। स्खल अत सलोपः खल अत किमुक्तम् अन्त्यस्य अकारस्य इत्त्वञ्च। नाम प्रत्ययः तकारः तकारोत्तरवर्ती अकारः वर्तते इत्थं खल अत खलतिः इति सिद्ध्यति। तत्सर्वं मूले उक्तं खलु। अच प्रत्ययान्तस्य इत्त्वञ्च अतच प्रत्ययान्तस्य इत्त्वञ्च नाम इदं निपात्यते। खलतिर्निष्केशशिराः एवं खलु। निष्केशं वर्तते शिरः यस्य सः निष्केशशिराः निष्केशशिरसि निष्केशशिरसौ निष्केशशिरसः एवं रूपाणि पुल्लिङ्गे भवेयुः इति। खलतिः इत्यत्र विशेषः पुल्लिङ्गे शब्दः अयं। स्त्रीलिङ्गे अपि कदाचित् कृतिकारादक्तिनः इति भवेत्। एषा खलती इति नित्यपुंलिङ्गत्वं चेत् तत्तु द्रष्टव्यं। तथा न स्यात् वस्तुतः। अस्तु। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। शीङ्क्षपिरुगमि। मूले समग्रं सूत्रं पठामः। शीङ्क्षपिरुगमि वञ्चि जीविप्राणिभ्योऽथ सप्त वर्तन्ते अत्र शीङादयः। प्रथमं पदं शीङ्क्षपि कवि वञ्चि जीविप्राणिभ्यः इति पञ्चम्यन्तं भवति। अथ इति प्रथमान्तं भवति। तत्र सप्तभ्यः अथः स्यात् इत्युक्तं मूले। अर्थसहितां व्याख्याता पठन्नस्ति धातून्। शीङ् स्वप्ने शपाक्रोशे रुशब्दे गम्लुगतौ वञ्चुगतौ जीवप्राणधारणे प्रपूर्वः अनप्राणने एभ्यः अथ प्रत्ययः स्यात् इत्यर्थः। सम्यक्। शपथः अजगरः एवं वा सर्पविशेषः। शयथः इति क्षन्तव्यं। तर्हि व्याख्याते गुणे अयादेशः। शी अथ गुणः भवति शे अयादेशः एचोयवायः। शय अथ शयथः कः अजगरः शेते आधिक्येन अतः। शयानकः इत्यपि पूर्वं नाम एकमागतं खलु सर्पविशेषाय। शपधातोः अथ प्रत्यये शपथः इत्युच्यते। शपथः अर्थात् सङ्कल्पविशेषः खलु। अस्तु। ततः रु धातोः रुशब्दार्थकः अस्ति खलु। रवथः रु अथ धातोः गुणः अवादेशः। रवथः कोकिलः इत्युक्तं मूले।
गमधातुः अग्रे वर्तते। अथचि गमथः कोऽर्थः पथिकः पन्थाश्च इति अर्थः। ततः वञ्चि इति धातुः अस्ति खलु, वञ्चुगतौ। वञ्चथः कोऽर्थः धूर्तः इति मूले अर्थः उक्तः अस्ति। वन्दीति पाठे कर्मणि कर्तरि वा प्रत्ययः, वन्दते वन्द्यते वा वन्दथः स्तोता स्तुत्यश्च। वञ्चि इत्यत्र क्वचित् वन्दिति पाठोऽपि दृश्यते इति भावः, तथा चेत् वन्दथः इति भवति इति भावः। तदा कर्मणि कर्तरि वा प्रत्ययः भवति इति भावः। कर्मणि बाहुलकात् उणादयो बहुलम् इत्युच्यते खलु, अन्यथा कर्तरिकृत् इति सम्बध्यते खलु, यतः उणादीनामपि कृतकोटौ स्थापितत्वात्। अस्तु, केन? पाणिनिना इति भावः। जीवधातुः अग्रे अस्ति प्राणधारणकः, तथा जीवथः कोऽर्थः आयुष्मान्। प्राणधातुः प्राणधः बलवान् व्याख्यातः अनितेः इति णत्वं सूत्रं पूर्वं पठितमस्ति अस्माभिः। धातुः तु अन् इत्येव भवति, अनप्राणने, परन्तु प्रपूर्वकात् अनप्राणने इति धातुः वर्तते अत्र, अतः अनितेः इति णत्वं भवति। कोऽर्थः प्राणथः अर्थात् बलवान्, बाहुलकात् छमिदभिभ्यां शम अपि च दम् आभ्यामपि भवति। शमथस्तु शमः, शान्तिर्दान्तिस्तु दमथः, दमथो दमः इति कोशवाक्यमपि उदाहृतवान्। तत् सर्वमिदं बाहुलकात् प्रवर्तते इति भावः। अग्रिमं सूत्रं भृञश्चित् इति। भृञ इति पञ्चम्यन्तं, चित् इति प्रथमान्तं। शीङ्क्षपित्यात् सूत्रात् अथः इति अनुवर्तते। सम्यक्। तत्र व्याख्यातः सूत्रार्थं कथयति। डुभ्र्यधारणपोषणयोः अस्मात् नाम इत्यस्मात् धातोः अथ प्रत्ययः स च चित् इति। भृ अथ चित् करणं स्वरार्थं, भृ अथ भरतः चित्तं सर्वविशेषार्थम् इत्युक्तं। लोकपालः भरतः कः भवति, भरतः कः भवति, लोकपालः इति भवति। सम्यक् इति विशेषः। ततः राज्ञः अपि नामान्तरम् अथवा पर्यायान्तरं भवति, भरतः इति। अस्तु, अग्रे सूत्रं भवति मूले व्याख्यानं च रुदिविदिभ्याङ् इति। रुदिविदिभ्याम् इति पञ्चम्यन्तं भवति, ङित् इति प्रथमान्तं भवति। शीङ्क्षपीत्यात् सूत्रात् अथः इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति। रुदिर् अश्रुविमोचने विदज्ञाने आभ्याम् अथ प्रत्ययः ङित् स्यात् इत्यर्थः। रोदिति रुदत्थः शिशुः इत्यस्ति। सम्यक्। ङित्वान् गुणः गुणो न भवति, अन्यथा रोदथः इति भवति स्म। वेत्तीति विदत्थः यः जानाति सः विदत्थः इति भवति। अग्रिमं सूत्रम् उपसर्गे वसेः इति। उपसर्गे इति सप्तम्यन्तं भवति, वसेः इति पञ्चम्यन्तं भवति। प्रकृते तदेव शीङ्क्षपीत्यात् सूत्रात् अथः इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति। उपसर्गे उपपदे वस निवासे अस्मात् अथः स्यात्। सम्यक्। तर्हि आवसथः गृहम्, आवसत् इति आङ्-उपपदे वसेः प्रत्ययः इति कथयति व्याख्यातः। संवसथो ग्रामः, समुपसर्गपूर्वकात् वसधातोः अथचि क्षन्तव्य अथे प्रत्यये संवसथः इति शब्दः सिद्धः भवति। ग्रामः इति तस्य अर्थो भवति इति भावः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। अत्यविचमितमि, मूले सूत्रं पठामश्चेत् अत्यविचमितमि नमि रभि लभि नमि नभि तपि पति पनि पणि महिभ्यो असच प्रत्ययविधायकमिदं सूत्रं भवति। तत्र
अत्यवित्यादि प्रथमं पदं पञ्चम्यन्तं भवति, असचिति प्रथमान्तं भवति। व्याख्याता अत्र सर्वान् धातून् अर्थसहितान् पठति। मूले तु उक्तवान् त्रयोदशभ्यः असत् स्यात्, व्याख्याता वदति। अत सातत्यगमने अवरक्षणादौ चमू अदने तमुकाङ्क्षायां णमप्रह्वत्वे शब्दे रभराभस्य डुलभष्प्राप्तौ णभहिंसायां तपसन्तापे पतुलुगतौ पनव्यवहारे स्तुतौ च पण च महापूजायाम् एभ्यः असच इत्यर्थः इति भावः। तर्हि प्रकृते उदाहरणानि पश्यामः तावदेव। प्रथमः धातुः भवति तत्र सूत्रे परिगणितः अत्, सातत्यगमनार्थकः। असच प्रत्यय, असचः अस इति अवशिष्यते। अत अस अतस इति सिद्ध्यति। मूले पश्यन्तु, अतति अततीत्यतसो वायुः आत्मा च। व्याख्याता कथयति अतसि स्यादुमा क्षुमा इत्यमरः गौरादित्वान् ङीष् गौरादित्वान् ङीष् क्व अतसी इत्यत्र इति भावः। स्त्रीलिङ्गे एवम् अर्थान्तरमपि दृश्यते। शेषं स्पष्टं, नाम अन्यानि उदाहरणानि सामान्यानि एव, क्लेशो नास्ति इति भावः। अस्तु, द्वितीयः धातुः भवति अवरक्षणादौ। तस्य मूले उक्तम् अवतीत्यस इति। अवसः कः? राजा भानुश्च इति भावः। क्षम धातुः अग्रे भवति क्षमन्त्यस्मिंश्चमसः, एवं खलु। सोमपानपात्रं क्षन्तव्यः, क्षम नास्ति अग्रिमः, अग्रे तु चमु इति धातुः वर्तते खलु। अतः किम् उक्तवान् मूले? चमन्ति अस्मिंश्चमसः सोमपानपात्रविशेषः, सोमपानं येन क्रियते तादृशपात्रविशेषः चमस् इत्युच्यते। अग्रे तमु काङ्क्षायाम् इति धातुः भवति। तत्र मूले उक्तवान् ताम्यति अस्मिन्निति तमसः अन्धकारः, अन्धकारार्थे अयं शब्दः सिद्धः भवति। णम अर्थात् नम धातुः अग्रे भवति। नमसः अनुकूलः, नमसः इत्यपि तत्र पदं भवति अनुकूलार्थे। रभराभस्य भवति रभसः वेगहर्षयोः, वेगार्थे हर्षार्थे च भवति। लभधातुः अग्रिमः भवति, तस्मात् असचि, असच् प्रत्ययः अस्ति खलु सर्वत्र। लभ असच, लभसः धनं याचकश्च। ततः अग्रे णभहिंसायां णोनः इति भवति, नभ इति अवशिष्यते। नभते नभ्यति वा नभसः, कः? आकाशः। तपधातोः असचि, तपसः पक्षीचन्द्रश्च इति मूले उक्तं। पल् गतौ, पल् इति नास्ति, पत्ल इति व्याख्यात्र तत्र लकारः एव लिखितः, तत्र तकारः कर्तव्यः। पत्ल गतौ, भवतां व्याख्यां शुद्धं चेत् क्लेशो नास्ति। पत्ल इत्यस्मात् असचि इति सति पत्ल इति धातोः असचि। पतसः पक्षी, लु इति तु इदित्वात् गच्छति, पक्षी इति भवति। ततः पन इत्युक्तं खलु, अतः तत्र उच्यते पन असचि पनसः कण्टकीफलः इति, नाम फलविशेषो भवति। कटहल् इति भाषायाम् अपभ्रंश, नाम हिन्द्यादिभाषायाम् उच्यते। पण इति अपि अत्र गृह्यते। पणि इत्युक्तं खलु, अतः पण च तस्मिन्नेव अर्थे भवति। पणसः पण्यद्रव्यम्, एतद् द्रव्यविशेषार्थे भवति। अन्तिमः धातुः भवति मह इति धातुः, पूजार्थकः धातुः भवति। अतः महसं, तदेव असच प्रत्ययः मह अस महस, महसं ज्ञानम् इति च उदाहरणमत्र भवति इति भावः। एतावान् विशेषः अस्मिन् सूत्रे प्रवृत्तः। वयम् अग्रिमं सूत्रं तु अग्रिमे पाठे एव पठिष्यामः, यतः अद्यतनपाठस्य कालः अस्माकम् अधुना सम्पन्नतां प्रति गच्छति। मङ्गलाचरणं कुर्मः। श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उणादिप्रकरणे तृतीयस्य पादस्य
पञ्चम एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।